अस्मन्निरेहितं मा अवततनुषुको सहस्राक्षसते पुरेर्निशिरशल्यानां मुखाशिवो नः सुमना भवन् याना तथा यदृषभयो वाभ्यामदते नमो वाभ्यान्दवधन्वने मानो महन्तमदमानोर्भगं मानव छन्दमदमानुजितं मानोपदी पितरं मोदमातरं मानः प्रियार्धन्वो मानसो केतन ए मानायुखिमानो गोखमानो सेफुदीर्घः मानो वीरान्द्रभाविनो वधीरविभन्तः स्वर्विद्वहवामहे नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च त्र्यम्बकं यजामहे उर्वारुकमिव वन्दनामृतोन्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव वन्दनादितोन्मुक्षीयमामृतः जातं प्रपद्यामि सत्यो जाता एव नमो नमः भवे भवे नादि भवे भवसे मां भवोर्भवाय नमः वामदेवाय नमो ज्येष्ठाय श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कल्विकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रथमनाय नमः सर्वभूतमनाय नमो मनोमनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वसर्वेभ्यो नमः श्रेयस्वरूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्।